गणान्त्वगणपतिगृह्वामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आ न शृण्वन्नोतिभिः सीतसादनम् आसत्येन रजस वर्तमानो निवेशयन्नमृतम् मर्त्यम् च नसवितारथेदा स वितारथेन देवो याति भुवन विपश्यन् अग्निन्दोतम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनाञ्चतुष्पदमुत चद्विपदा निष्क्रीतो यञ यज्ञियम् भागमेतुरायस्पोषाय जमानस्य सन्तु ओ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः ्यायस्व समेतु ते विश्वतः सोम वृष्णियम् भव वाजस्य सङ्गते अप्सु मे सोमो अब्रवेदन्तर्विश्वानि भेषजा विश्वशम्भुवमापश्च विश्वभेषजीः गौरे मीमायसलीलानि एकपदी द्विपदी स चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरपरमे व्योमन् ओ अधिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः ओ अग्निर्मूर्ध्वादिवः ककुत्पतिः पृथिव्या अयम् अपागुम् रेतागुंसि जिन्वती स्यो ना पृथिविभवानृक्षरानिवेशनी यच्छ नः शर्म क्षेत्रस्य पतिना वयगुम् हिते जयामसि गामश्वम् पोषयित्मासनो मृडातीदृशे ओ अधिदेवताप्रत्यधिदेवतासहिताय अङ्गारकाय नमः ओ उद्बुद्ध्यस्वाग्ने प्रतिजागृह्येण मिष्टा पूर्ते स गुंसु जेथामयम् च पुनः कृण्वगस्त्वा पितरम् युवानमन्वा तागुंस्येत्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेधानिदधे पदम् समूढमस्य पागुम् सुरे विष्णो रराटमसि ओः पृष्ठमसि विष्णोऽस्न्यत्रे स्थो विष्णो स्यूरसि विष्णो अर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ओ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः बृहस्पते अतियदर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्धीत यच्चपसर्त प्रजात तदस्माशुद्रविनन्द्ये हि चित्रम् इन्द्रमरुत्व इह पाहि सोमम् अपि तस्य तव प्रणीति तव शूरशर्मन्ना विवासन्ति वासन्ति कवयः सु यज्ञाः ब्रह्म प्रथमम् सुरुचो वेन आवह स बुद्धिया उपमा अस्य विष्ठा सतश्च यो निमसतश्च प्रत्यधिदेवता सहिताय बृहस्पतये नमः ओ प्रवः शुक्राय भानवे भरद्वम् हव्यम् मतिम् चाग्नये सुपूतम् यो दैर्व्यानि बानुषा जनो गुंषी अन्तर्विश्वानि विद्मना जिगाति इन्द्राणी मासुनारिषु सुपत्नी महमश्रवम् न ह्यस्य अपरम् च न जरसामरते पतिः इन्द्रम्बो विश्वदस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः ओ प्रत्यधिदेवता सहिताय शुक्राय नमः ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शयोरभिस्रवन्तु महा प्रजापतेन त्वदेतान्यो विश्वजातानि परिता बभूव यत्कामास्ते जुगुमस्तन्नो अस्तु वयग्रस्यमपतयोरयेण यमयमप्रस्तरमाहि सीदाङ्गिरोभिः पितृभिः संविधानः आत्त्वा मन्त्रा कविशस्ता वहं न राजन् हविषमादयस्व ओ प्रत्यधिदेवता सहिताय शनैश्चराय नमः ॐ mm. कयानश्चित्र आभुवदूती सदा वृधः सखा mm. कया सचिष्ठया वृता वायङ्गौः पृश्निरक्रमे पुनः पितरम् च यत्ते देवे निरृतिराबन्धदामग्रीवास्वविचत्यम् इदम् ते तद्विश्याम्यायुषोणमध्यादथा जीवः पितुमद्धि प्रमुक्तः ओ प्रत्यधिदेवता सहिताय राघवे नमः केतुम् कृतवेपेशो के मर्या अपेषसे समुषद्भिरजायथाः ब्रह्मा देवानाम् पदवेः कवीना महिषो मृगाणाम् श्येनो गृधिरा नागस्वधितिर्वनागुम्सोमः पवित्रमत्येति रेभङ्गे स चित्रचित्रञ्चितयन्तमस्मे चित्रक्षत्रचित्रतमम् वयोधा चन्द्रम् मृगिम् पूर्वीरम् बृहन्तम् चन्द्रचन्द्राभिर्गृणते यूवस्व ओ अधिदेवता प्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः आदित्यादिनवग्रहदेवताभ्यो नमो नमः